त्रिपादोर्धौदये पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं चक्रामतु साधनानसने अभि तस्माद्विराडजायताम् विराजो अधिपूरुषः स जातो अत्युरिच्यताम् पश्चाद्भोमिबुधोदरः यत्पुरुषेण हविषाणाम् देवायज्ञवतन्वताम् वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मः शरद्भविः सप्तास्यादन्वरिधयः त्रिः सप्तसमिधकृताः देवायज्ञम् तन्वानाः अबध्नन् पुरुषम् वसम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमकृतः तेन देवा अजयन्त साध्यारुषयस्तये तस्माद्दिज्ञात् सर्वहुतः सम्प्रतम् पृषदाज्यम् वसोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यास्तये तस्माद्दिज्ञात् सर्वहुतः रजः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् गणनिवासाय